ಶ್ರೀಮತೆ ರಾಮಾನುಜಾಯ ನಮಃ. अस्मद्गुरुपरम्परायै नमो नमः. ಶ್ರೀಶೈಲೇಶ भात्रन्धी भक्त्यादिगुणार्णवं यतीन्द्रपर्वणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुग्मव्यामोहतस्तदितराणि तृणाय मेने अस्मद्गुरोर्भगवतो श्रीकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये. अशेषचिदचिद्वस्तुशेषिणे शेषशायिने निर्मलानन्दकल्याणनिधये विष्णवे नमः. परं ब्रह्मैवाज्ञं भ्रमपरिकतं संसरति तत्परोपाध्यालीढं विवशमशुभस्यास्पदमिति श्रुतिन्यायापेदं जगति विदितं मोहनमिदं तमो येनापास्तं स हि विजेते यामनमूलिः. वाक्यकारश्च एतत् सुस्पष्टमाह हिरण्मयः पुरुषो दृश्यते इति प्राज्ञः सर्वान्तरस्यात् लोककामेशोपदेशात् तथोदयात् पाप्मनाम् इत्यादिना तस्य च रूपस्य नित्यादिवाक्यकारेणैव प्रतिषिद्धं स्याद्रूपं कृतकमनुग्रहार्थं तच्चेतसामैश्वर्यात् इति उपासितुः अनुग्रहार्थः परमपुरुषस्य रूपसङ्ग्रहः इति पूर्वपक्षं कृत्वा रूपं वादीन्द्रियम् अन्तःकरणप्रत्यक्षनिर्देशात् इति यथा ज्ञानादयः परस्य ब्रह्मणः स्वरूपतया निर्देशात् स्वरूपभूताः गुणाः तथा इदमपि रूपं श्रुत्या स्वरूपतया निर्देशात् स्वरूपभूतम् इत्यर्थः. एतद्व्याख्यातम् अन्यदैव विश्वसृजो रूपं तत्तु न चक्षुषा ग्राह्यं मनसात्वकरोषेण साधनान्तरतया गृह्यते न चक्षुषा गृह्यते नापि मनसा तु विशुद्धेन इति श्रुतेः. न ह्यरूपायाः देवतायाः रूपमुद्दिश्यते यथा भूतवादिः शास्त्रं महारजनं वासः वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तादिति करणान्तनिर्देशाच्च साक्षिणः इत्यादिना हिरण्मयः इति रूपसामान्यात् चन्द्रमुखवत् न मय तत्र विकारमहदाय प्रयुज्यते अनारभ्यत्वात् आत्मनः इति यथा ज्ञानादिकल्याणगुण आनन्त्यनिर्देशात् अपरिमितकल्याणगुणविशिष्टं परं ब्रह्म इत्यवगम्यते. एवम् आदित्यवर्णं पुरुषम् इत्यादिनिर्देशात् स्वानुरूपकल्याणः परब्रह्मभूतः पुरुषोत्तमः नारायणः इति ज्ञायते. तथा अस्येषाना ह्रीश्च ते लक्ष्मीश्च पत्न्यो सदा पश्यन्ति सूरयः तमसः परस्तात् क्षयन्तमस्य रजः पराके इत्यादिना पत्नीपरिजनस्थानादीनां निर्देशादेव तथैव सन्तीत्यवगम्यते. यथाह भाष्यकारः यथा भूतवादिः शास्त्रम् इति एतदुक्तं भवति यथा सत्यं ज्ञानवन्तं ब्रह्म इति परमात्मस्वरूपं समस्तहेयप्रत्यनीकानवधिकानन्दैकतानस्त्वया अपरिच्छेद्यतया च सकलेतरविकलविलक्षणं तथा यः सर्वज्ञः सर्ववित् परास्य शक्तिविविधैव श्रूयते स्वाभाविकी ज्ञानबलक्रिया च तमेव भान्तमनुभाति सर्वं तस्य भासा सर्वविदं विभाति इत्यादि निर्देशात् निरतिशयासङ्ख्ययाश्च गुणाः सकलेतरविलक्षणाः तथा आदित्यवर्णम् इत्यादिनिर्देशात् रूपपरिजनस्थानादयश्च सकलेतरविलक्षणाः स्वासाधारणाः अनिर्देश्य स्वरूपस्वभावाः इति. ಶ್ರೀಮತೆ ರಾಮಾನುಜಾಯ ನಮಃ. ವೇದಾರ್ಥಸಂಗ್ರಹೆ ಕ್ರಮಪ್ರಾಪ್ತಃ ಶಬ್ದಗತಬೋಧಕತ್ವಶಕ್ತೇಃ ಸ್ವಾಭಾವಿಕತ್ವವಿಚಾರಃ. ತದತ್ರ ಗ್ರಂಥಭಾಗಸ್ಯ ಪಾರಾಯಣಂ. ವೇದಾಃ ಪ್ರಮಾಣಂಚೇದ್ ವಿಧ್ಯರ್ಥವಾದಮಂತ್ರಗತಂ ಸರ್ವಂ ಅಪೂರ್ವಂ ಅವಿರುದ್ಧಂ ಅರ್ಥಜಾತಂ ಯಥಾವಸ್ಥಿತಮೇವ ಬೋಧಯಂತಿ. ಪ್ರಾಮಾಣ್ಯಂಚ ವೇದಾನಾಂ ಔತ್ಪತ್ತಿಕಸ್ತು ಶಬ್ದಸ್ಯಾರ್ಥೇನ ಸಂಬಂಧಃ ಇತ್ಯುಕ್ತಂ. ಯಥಾ ಅಗ್ನಿಜಲಾದೀನಾಂ ಔಷ್ಣ್ಯಾದಿಶಕ್ತಿಯೋಗಃ ಸ್ವಾಭಾವಿಕಃ ಯಥಾ ಚ ಚಕ್ಷುರಾದೀನಾಂ ಇಂದ್ರಿಯಾಣಾಂ ಬುದ್ಧಿವಿಶೇಷಜನನಶಕ್ತಿಃ ಸ್ವಾಭಾವಿಕೀ ತಥಾ ಶಬ್ದಸ್ಯಾಪಿ ಬೋಧನಶಕ್ತಿಃ ಸ್ವಾಭಾವಿಕಿ.
न च हस्तचेष्टादिवत् संकेतमूलं शब्दस्य बोधकत्वम् इति वक्तुं युक्तम्। अनाद्यनुसन्धान अविच्छेदेऽपि संकेतयितृपुरुष अज्ञानात् यानि संकेतमूलानि तानि सर्वाणि साक्षाद्वा परम्परया वा जायन्ते ज्ञायन्ते न च देवदत्तादिशब्दवत् कल्पयितुं युक्तम्। तेषु च साक्षाद्वा परम्परया वा संकेतो ज्ञायते। गवादिशब्दानां तु अनाद्यनुसन्धान अविच्छेदेऽपि संकेताज्ञानादेव बोधकत्वशक्तिः स्वाभाविकी। अतः अज्ञादीनां दाहकत्वादिशक्तिवत् इन्द्रियाणां बोधकत्वशक्तिवच्च शब्दस्यापि बोधकत्वशक्तिः आश्रयणीया। ननु इन्द्रियवत् शब्दस्यापि बोधकत्वं स्वाभाविकं चेत् सम्बन्धग्रहणं बोधकत्वाय किमित्यपेक्षते लिङ्गवत् इत्युच्यते। यथा ज्ञातसम्बन्धनियमं धूमादि विज्ञानजनकं तथा ज्ञातसम्बन्धनियमः शब्दः अपि अर्थविशेषबुद्धिजनकः। एवं तर्हि शब्दोऽपि अर्थविशेषस्य लिङ्गमित्यनुमानमेव स्यात्। मैवं शब्दार्थयोः सम्बन्धः बोध्यबोधकभाव एव। धूमादीनां तु सम्बन्धान्तरम् इति तस्य सम्बन्धस्य ज्ञानद्वारेण बुद्धिजनकत्वम् इति विशेषः। एवं गृहीतसम्बन्धस्य बोधकत्वदर्शनात् अनाद्यनुसन्धान अविच्छेदेऽपि संकेताज्ञानात् बोधकत्वशक्तिरेव इति निश्चीयते। शब्दः इति चेत् वेदः सर्वमेव प्रमाणम्। वेदः पूर्णरूपेण प्रमाणम्। तत्र वेदः अर्थं ज्ञापयति। तदपि यथावस्थितमेव अर्थजातं बोधयन्ति वेदाः। अविरुद्धम् अर्थं बोधयति, विरुद्धार्थबोधः न भवति। तदपि श्रुतौ विद्यमान अर्थस्य बोधं श्रुतौ प्रतिपादितस्य अर्थस्य बोधः विविधैः प्रमाणैः अपि अस्माभिः विनिश्चीय अवगम्यते। तदानीं सः वेदः किं रूपेण भवति इति चेत् विधिरूपेण भवति, कुत्रचित् अर्थवादरूपेण भवति, मंत्ररूपेण भवति, नामधेयरूपेण कुत्रचित् भवति। एवं विविधप्रकारेण विध्यर्थवादमन्त्रादिरूपेण वेदः भवति। सर्वोऽपि वेदः अविरुद्धम् अर्थसमूहम् अस्मत्कृते बोधयति। शब्दः यम् अर्थं बोधयति स च अर्थः
यदा उत्पन्नः तदानीं तस्य अर्थस्य कृते सः शब्दः आगतः अथवा शब्दः यो वर्तते सः अर्थं बोधयति इति चेत् तदानीं यदा कदाचित् आरम्भः तस्य तु भवेदेव खलु। अतः अनादिः वेदः इति कथमुच्यते, नित्यः वेदः इति कथमुच्यते। शब्दोऽपि कण्ठताल्वाद्यभिघातादिना खलु खलु जायते। अर्थजातमालोक्य तदनुगुणत्वेन रूपेण शब्दः समुत्पन्नो भवेत्। अतः वेदः नित्यः सः प्रमाणं तदेव आधारीकृत्य सृष्टिस्थितिलयादिकमपि चलति इत्यादि रूपेण उपपादनम् इत्यादि कथम् अस्माभिः अवगन्तुं शक्यते इति जिज्ञासायां सत्यां साक्षात् जैमिनिः महर्षिः एव तत्कृते प्रत्युत्तरं यच्छति। औत्पत्तिकस्तु शब्दस्य अर्थेन सम्बन्धः। शब्दस्य अर्थेन सम्बन्धः उत्पत्तिसमये एव समागतः। शब्दः यदा उत्पन्नः तदानीमेव अर्थेन सह सम्बन्धः तेन सहैव वर्तते। शब्दः नित्यरूपेण अस्ति, अतः अर्थेन सह सम्बन्धः अपि नित्यरूपेण वर्तते। केनापि कदाचित् सः शब्दः अर्थमनुसृत्य उत्पादितः इत्येवं रूपेण नास्ति। अर्थेन सह तस्य सम्बन्धः शब्दस्य उत्पत्तिसमये एव, शब्दस्य उत्पत्तिसमये एव वर्तते। वेदस्य यदा उपदेशः परमपुरुषः चतुर्मुखाय अकरोत्, उपदेशमकरोत्, तदानीमेव सः शब्दः अर्थबोधकरूपेणैव वर्तते। सः शब्दः अपि तदानीम् उत्पादितः अपि न, सः विद्यमानः एव वेदः शब्दः। तदेव उपपादयन्त्यपि। परमपुरुषः अपि वेदशब्देभ्य एव आदौ, वेदे यथा वर्तते तद्वदेव सृष्टिस्थित्यादिकमपि निखिलमपि सः करोति। अतः वेदः इत्याकारकः नित्यः। सः वेदः अपि परमपुरुषस्वरूपः एव, परमपुरुषः एव। परमपुरुषः वेदे वाणीविलासरूपेण राजते। अतः तस्य अर्थेन सह सम्बन्धः केनापि सङ्केतितः नास्ति। यथा इदानीं वर्ड काइनिंग इत्येवं रूपेण उच्यते। शब्दः काइन् क्रियते, उत्पद्यते, उत्पाद्यते इति अर्थानुगुणं। यथा टेक्निकल टर्म्स इत्यादि रूपेण यद् आयाति तत्सर्वमपि उत्पादित एव खलु भवति। अतः तदाधारेण वेदः अपि तत्तादृशः एव खलु भवेत् इति तत्समाना चिन्ता तत्र भवति। तदानीं जैमिनिः वदति शब्दस्य अर्थेन सह सम्बन्धः औत्पत्तिकः, उत्पत्त्याधारितः एव। शब्दोत्पत्तिसमयादेव अर्थेन सह सम्बन्धः अस्ति। शब्दः नित्यरूपेण वर्तते, अर्थेन सह सम्बन्धः अपि नित्यरूपेण वर्तते। सः स्वभावसहजः अर्थेन सह सम्बन्धः। औत्पत्तिकः इति चेत् स्वाभाविकः इत्यर्थः।
कथम् इति चेत् तत्कृते दृष्टान्तं दर्शयति। यथा अग्नेः औष्ण्यं स्वभावसहजो गुणः, जलस्य शीतता स्वभावसहजो गुणः, इन्द्रियस्य अर्थदर्शनयोग्यता तदपि स्वाभाविकी शक्तिः। इन्द्रिये कोऽपि तादृशीं शक्तिं न उत्पादयति। अग्नौ औष्ण्यशक्तिं न कोऽपि उत्पादयति। अग्निः यदा आगतः तदानीम् अग्निः सहैव तत्तादृशः औष्ण्यशक्तिः भवत्येव। अतः सः स्वभावसहजो गुणः इत्युच्यते। स्वभावसहजो गुणः नाशं न प्राप्नोति। यदा तन्मूलवस्तुनः नाशः तदानीमेव तदपगच्छति। तावत्पर्यन्तं तद्द्रव्ये तद्वस्तुनि तद्भवत्येव। यथा कदाचित् अस्माकं जनानां मध्ये अपि तस्य स्वाभाविको गुणः इति वदामः। तस्य स्वाभाविको गुणः इति चेत् सः स्वभावसहजः गुणः स्वभावे एव वर्तते, स्वभावरूपेणैव वर्तते, भावे एव वर्तते। यदा भावः अपगच्छति न यावत्पर्यन्तं एषः देहः भवति तावत्पर्यन्तं तेन सह उत्पन्नः गुणः तथैव तिष्ठति तस्मिन्। एवं वेदः शब्दः तदुत्पत्तिसमयादेव तत्समयादेव तस्मिन् स्वाभाविकः गुणः सहैव भवति। वेदः नित्यः, अतः तद्गतः अर्थबोधनशक्तिः अपि नित्यरूपेण तस्मिन् एव भवति। अतः अर्थबोधः इत्याकारकः कश्चन जन्यजनकभावादिरूप सम्बन्धरूपः नास्ति। जन्यजनकपितापितृभावादिकं तु यदा जनिः तदानीमेव सः सम्बन्धः। यदा अग्रजरूपेण जायते तदानीं भ्रातृभगिनीभावः भ्रातृभावः इत्याकारकः सम्बन्धविशेषः आयाति। एवं रूपेण शब्देन सह सङ्केतयितुः पुरुष आधारेण आगतः नास्ति, सङ्केतितः नास्ति इत्यर्थः। अतः दर्शयति हस्तचेष्टादिना सङ्केते कृते यथा बोधः भवति तत्तादृशः न। यद्यपि हस्तचेष्टादिसङ्केतादिनापि अर्थबोधः भवति परन्तु सः कदाचित् कस्माच्चित् आरब्धो भवति। अतः सङ्केतयितुः पुरुषाधारेण समुत्पन्नः एषः शब्दः न, अपि तु स्वाभाविकः एव अयं सम्बन्धः अर्थेन सह विद्यमानः। तदत्र साधयति पश्यन्तु। अर्थजातं सर्वम् अपूर्वमेव अर्थं वदति। तत्रापि एकम् अपरमपि अस्माभिः आलोकनीयम्। उपपाद्यमानः अर्थः पूर्वं केनापि प्रमाणेन अवगतः नास्ति। तदानीं पूर्वं ज्ञातमेव तदानीं यदा नूतनरूपेण उच्यते तदानीं सः अर्थः अनुवादरूपो भवति। येन केनापि प्रमाणेन अवगतस्य अर्थस्य उपपादनं वेदेन भवति चेत् तदानीं सः विधिरूपो न भवति, अनुवादरूपो भवति। अतः प्रत्यक्षादिप्रमाणसिद्धस्यैव अर्थस्य उपपादनं वेदे क्रियते इत्यपि वक्तुं न शक्यते। केचन तु एवमपि आक्षेपं कुर्वन्ति खलु, शब्दस्य का आवश्यकता, प्रत्यक्षादिना एव अवगच्छति, प्रत्यक्षादिना अवगतस्यैव अर्थस्य खलु तत् उपपादनं करोति इति। न कदाचित् प्रत्यक्षादिप्रमाणसिद्धस्य अर्थस्य उपपादनं वेदः न करोति, अपि तु अपूर्वस्यैव अर्थस्य उपपादनं करोति।
अतः वेदः विधिरूपो भवति, मन्त्ररूपो भवति, ब्राह्मणरूपो भवति, भिन्नभिन्नरूपेण भवति, परन्तु अनुवादरूपः नास्ति सः। वेदे एव कुत्रचित् पूर्वं प्रोक्तस्य अपरत्र उपपादनम् अन्य अर्थ उपपादनार्थं भवति चेत् तदानीम् अनुवादो भवति। यदा भवन्तम् एकम् अहं दर्शयित्वा भवन्तमेव अनूद्य भवत्कृते अन्यत् किमपि विधानं करोमि तदानीम् अनुवादो भवति। परन्तु वेदः पूर्णरूपेण प्रत्यक्षादिप्रमाणसिद्धस्यैव अर्थस्य उपपादनं करोति, अतः अनुवादरूपम् इत्यपि वक्तुं न शक्यते, प्रत्युत अपूर्वः एव अयं शब्दः। अतः दर्शयन्ति विध्यर्थवादमन्त्रगतं सर्वम् अर्थजातम् अविरुद्धम् अर्थजातम् अपूर्वम् अर्थजातमेव यथावस्थितं बोधयन्ति। प्रामाण्यञ्च वेदानाम् औत्पत्तिकस्तु शब्दस्य अर्थेन सम्बन्धः इत्युक्तम्। प्रामाण्यञ्च वेदनात्, शब्दः वेदः प्रमाणं कथं? वेदनात्, ज्ञानादित्यर्थः। शब्दः किं ज्ञापयति? अर्थं ज्ञापयति। वेदनाद् वेदः प्रमाणं। वेदनम् इत्याकारकं कदा आरब्धं? येन केनापि सङ्केतितं भवेत् खलु, यत् न स्वाभाविकः अर्थेन सह सम्बन्धः। शब्दस्य अर्थेन सम्बन्धः औत्पत्तिकस्तु, औत्पत्तिक एव, स्वाभाविक एव। कथं? यथा अग्निजलादौ अग्निजलादीनाम् औष्ण्यादिशक्तियोगः स्वाभाविकः, अग्नेः औष्ण्यशक्तिः स्वाभाविकः, एवञ्च जलस्य शैत्यशक्तिः स्वाभाविकी, शक्तिः तथा इत्यर्थः। अपरमपि उदाहरणं दर्शयति। यथा च चक्षुरादीनाम् इन्द्रियाणां बुद्धिविशेषजननशक्तिः। चक्षुषः रूपाख्यबुद्धिविशेषशक्तिः, विशेषजननशक्तिः। श्रोत्रस्य शब्दज्ञानाख्य बुद्धिविशेष, शब्दज्ञानम् इति शब्दबुद्धिः, तद्बुद्धिविशेषजननशक्तिः तत्कृते अस्ति। अतः श्रोत्रेण शब्दस्य ग्रहणं, चक्षुषा शब्दस्य ग्रहणं श्रोत्रेण रूपस्य ग्रहणम् इत्यपि भवितुं नार्हति। कदाचित् कुत्रचित् चक्षुरेव श्रोत्रकार्यं करोति, यथा सर्पादिषु तत्कृते श्रोत्रं नास्ति, चक्षुश्रवाः इत्येवं रूपेण उच्यते। चक्षुषा एव तस्य ग्रहणं कुर्वन्ति, शब्दस्यापि ग्रहणं कुर्वन्ति। नाम शब्दग्रहणमिन्द्रिय, शब्दग्राहकमिन्द्रियमपि अस्माकम् अक्षिपटलं यथा वर्तते तथा अक्षिपटलमध्ये एव तत्शक्तिः अपि तत्कृते तत्र वर्तते इत्यर्थः इति। बुद्धिविशेषजननशक्तिस्तु अस्ति तत्तदिन्द्रियस्य, तत्तु स्वाभाविकमेव, सा शक्तिः स्वाभाविकी। तथा शब्दस्यापि बोधनशक्तिः स्वाभाविकी। संकेतयितृपुरुष आधारेण संकेताधारेण भवति इति तु न च हस्तचेष्टादिवत् संकेतमूलम्, हस्तचेष्टादिवत् संकेतमूलं नास्ति इति वक्तुं शक्यं, वक्तुं युक्तं। कथम्? अनाद्यनुसन्धान अविच्छेदेपि संकेतयितृपुरुषाज्ञानात्। अनाद्य अनुसंधान अविच्छेद, कदाचित् संकेतेपि अनादि अनुसंधानं वर्तते। एषः अपि घटः इत्येव वदति, सोऽपि वदति, एवम् अनाद्य अनुसन्धानोऽपि वर्तते। परन्तु तत्र संकेतयितृपुरुषः कः इत्येतस्मिन् विषये किमपि सूचना न लभ्यते। एष एव इति परम्परायाम् एतस्मादेव तदुत्पन्नम् इति वक्तुं न शक्यते। संकेतयितृपुरुषः
अत्र तु ज्ञायते साक्षात् भगवान् नारायणः एव स एव शब्दरूपेणापि आविर्बभूव प्रपञ्चरूपेणैव सः अभवत् शब्दरूपेणापि अभवत् अतः स एव तत्र शब्दस्य स्वरूपनिर्णयं करोति स एव तत्स्वरूपरूपेणापि भवति अतः तस्मात् आरब्धः अयं शब्दः इति चेत् स च आरम्भः इत्याकारकः अनादिरूपः आरम्भः आदिर्नास्ति तत् आरम्भस्य कृते अतः नित्यः यदा च शब्दः आगतः तस्मादपि आरभ्य अर्थेन सह तत् सम्बन्धं प्राप्यैव उपपाद्यमानं भवति अनाद्यनुसन्धान अविच्छेदेपि अनुसन्धानस्य अविच्छेदो वर्तते तथापि सङ्केतयितृपुरुषज्ञानं नास्ति एष एव इति वक्तुं न शक्यते यानि सङ्केतमूलानि तानि सर्वाणि साक्षात् वा परम्परया वा ज्ञायन्ते सङ्केतमूलशब्दाः ये वर्तन्ते ते तु कस्मात् आरब्धाः इति तु वक्तुं शक्यन्ते यस्मात् आरब्धः सः एव तस्य आरम्भकः इति ज्ञायते परन्तु अत्र तु एवं रूपेण सङ्केतयितुपुरुष अज्ञानात् एष एव इत्येवं रूपेण विनिर्णीय वक्तुं न शक्यते तस्मात् सङ्केतयितुपुरुष आधारेण आगतः शब्दः यो भवति सः शब्दः स्वाभाविकः अर्थेन सह सम्बन्धं प्राप्नोति इति वक्तुं न शक्यते परन्तु एषः वेदरूपः शब्दः यो वर्तते सः अर्थेन सह सम्बन्धं स्वभावसहजरूपेणैव अवधार्य उपपादयति इत्यर्थः इति न च देवदत्तादिशब्दवत् कल्पयितुं युक्तं तेषु साक्षाद्वा परम्परया वा सङ्केतो ज्ञायते देवदत्तः यज्ञदत्तः इत्यादि नामादिकं रामप्रियः कृष्णप्रियः इत्यादि रूपेण ये परं शब्दाः वर्तन्ते ते शब्दाः आरब्धाः सङ्केतयित् पुरुष आधारेण भवति तेपि किं कुर्वन्ति अत्र विद्यमानं शब्दं तत्र विद्यमानं शब्दम् उभयं संयोज्य शब्दद्वयं संयोज्य एकं शब्दम् इत्येवं रूपेण वदन्ति अथवा अन्यत्र श्रुतौ विद्यमानमेव शब्दमुपादाय एते तद्वदन्ति अनुवादरूपेण वदन्ति परन्तु सः शब्दः येभिः आरब्धः सङ्केतयितृपुरुषः वर्तते अत्र गवादिशब्दानां तु सङ्केतयितृपुरुषः नास्ति यथा देवदत्त यज्ञदत्त रामप्रिय कृष्णप्रियादिशब्दाः भवन्ति तद्वत् न भवति देवदत्तादिशब्दवत् कल्पयितुं युक्तं तेषु साक्षात् वा परम्परया वा सङ्केतो ज्ञायते सङ्केतः एतस्मादारब्धः इति वक्तुं शक्यते वयमपि वदामः खलु अस्माकं परम्परा अस्ति अस्मत्परम्परायां बहवः सम्पत्कुमाराः भवन्ति अस्मत्परम्परायां नरसिंहाचार्याः आदिका एवं रूपेण वदति चेत् तत्परम्परायां एषः शब्दः आरब्धः संयोजितः इत्येवं रूपेण ज्ञायते गवादिशब्दानां तु अनाद्यनुसन्धान अविच्छेदेपि सङ्केत अज्ञानादेव बोधकत्वशक्तिः स्वाभाविकी अनाद्यनुसन्धानं वर्तते अनुसन्धानस्य विच्छेदमपि कुत्रापि नास्ति अस्मत्पूर्वजाः कियत् पुरुषेभ्यः पूर्वमपि गवादिशब्दस्य प्रयोगमेव कुर्वन्तः आसन् अग्रेपि एवमेव कुर्वन्ति अतः पश्यन्तु अनाद्यनुसन्धान अविच्छेदः अस्ति अत्रापि तथापि सङ्केत अज्ञानादेव एषः सङ्केतः कस्मादारब्धः केन कृतः इत्येवं रूपेण कदापि न ज्ञायते अतः गोशब्दः एतादृशशास्त्रादिमद् वस्तुविशेषबोधने
समर्थः स्वभावतः एव समर्थः। अतः एते शब्दाः स्वाभाविकाः शब्दाः, अर्थेन सह स्वभावसहजमेव सम्बन्धं स्थापयन्ति। तत्तादृशाः इमे शब्दाः अपूर्वार्थबोधकाः वेदशब्दाः। अतः एते शब्दाः प्रत्यक्षादिप्रमाणेन अवगतस्यैव अर्थस्य उपपादनं करोति इति तु न। अतः बोधकत्वशक्तिः स्वाभाविकी। अतएव पूर्वम् उक्तम् इदानीम् अत्र प्रमाणयति। अतः अग्न्यादीनां दाहकत्वादिशक्तिवत् अग्नेः यथा दाहकत्वशक्तिः स्वाभाविकी, जलस्य शैत्यशक्तिः स्वाभाविकी, तथा एवम् इन्द्रियाणां बोधकत्वशक्तिः वर्तते। तत्तद् इन्द्रिया रूपादिबोधकत्वशक्तिः, रूपरसादिबोधकत्वशक्तिः इन्द्रियाणां यथा वर्तते, तथा शब्दस्य तो साक्षात् बोधकत्वशक्तिर्वर्तते, स्वाभाविकरूपेणैव बोधकत्वशक्तिः इति तु आश्रयणीया। अस्तु, यथा इन्द्रियाणां बोधकत्वशक्तिः उच्यते, रूपादिबोधकत्वशक्तिः स्वाभाविकी इति, तत्तज्ज्ञानजननशक्तिः इति, तद्वत् इति उच्यते चेत् शब्दस्यापि अर्थेन सह कश्चन सम्बन्धः भवेत् खलु। ननु च इन्द्रियवत् शब्दस्यापि बोधकत्वं स्वाभाविकं चेत् सम्बन्धग्रहणं बोधकत्वाय किमप्यपेक्षते लिङ्गात्। शब्दस्य अर्थेन सह सम्बन्धः भवेत् चेत् तत्र कश्चन सम्बन्धः भवेत्। यथा इन्द्रियं रूपं जननं दर्शयति, तदानीं सन्निकर्षाख्यः कश्चन सम्बन्धविशेषः भवत्येव अत्र। एवं रूपेण कश्चन सम्बन्धः अपि अत्र भवेत् खलु अर्थेन सह। कथं तत् यथा ज्ञातसम्बन्धनियमः धूमादिः, धूमः अग्निना सह सम्बन्धं प्राप्नोति जन्यजनकभावरूपेण, महानसादिषु आलोकितः। अतः इदानीं केवलं धूमं पश्यति चेत् तस्य जनकः कश्चित् भवेदेव इति अनुमीयते। तत्र तु जन्यजनकभावः सम्बन्धः गृहीतः। तद्वत् अत्र शब्दस्य अर्थेन सह अपि कश्चन सम्बन्धविशेषः गृहीतः भवेत्। तद्ग्रहणं यदा भवति तदानीं सः सम्बन्धः गृहीतः इति भवति, स्वाभाविकः इति न स्यात् खलु इति आक्षेप्तुः आशयः। यत् सम्बन्धग्रहणं बोधकत्वाय किमप्यपेक्षते, यथा धूमादिः अग्न्यादिजनकम् अग्न्यादिज्ञानजनकम्, प्राप्तसम्बन्धः एव धूमादिः, केन सह अग्निना सह प्राप्तसम्बन्धः एव धूमादिः अग्न्यादिज्ञानजनकं, तथा तथा ज्ञातसम्बन्धः नियमः एव शब्दः अपि अर्थविशेषबुद्धिजनकः। ज्ञातसम्बन्धनियमः एव शब्दः, शब्दस्य कृते कश्चन सम्बन्धो अस्ति, तेन सम्बन्धेन अर्थेन सह सम्बन्धं प्राप्नोत्येव। प्राप्तसम्बन्धः एव शब्दः तमर्थं बोधयति इति किमर्थं न स्यात्। गौः इति शब्दोऽस्ति, सः शब्दः अर्थेन सह प्राप्तसम्बन्धः एव। अतः गोशब्दः तादृशं शास्त्रादिमद् वस्तुविशेषबोधकं भवति। घटशब्दः कम्बुग्रीवादिमद् व्यक्तिविशेषबोधकं भवति इति किमर्थं न स्यात्। एवं तर्हि शब्दस्यापि अर्थविशेषस्य लिङ्गमित्यनुमानमेव स्यात्। अतः शब्दः अपि अर्थविशेषस्य अनुमापकमेव भवति, अर्थस्य अनुमानमेव क्रियते। एषः शब्दः एतस्मिन् शब्दे एतादृशबोधजनकत्वं वर्तते, सम्बन्धः अस्ति, अतः तमर्थं बोधयति
यथा धूमादौ गृहीतं तद्वदेव अनुमापकमेव स्यात् शब्दस्य अर्थेन सह सम्बन्धः इत्याकारकः। शब्दबोधकः शब्दः अर्थं बोधयति चेत् शब्दः अर्थम् अनुमिनोति इत्येव खलु वक्तव्यम्। अनुमापकमेव भवति शब्दः, अनुमापक एव भवति शब्दः इत्यपि आक्षेपे सति वदति मय्येवम् शब्दार्थयोः सम्बन्धः बोध्यबोधकभावः एव। तत्र वह्निधूमयोः जन्यजनकभावसम्बन्ध आधारेण अत्र केवलं धूमस्य ग्रहणं कृत्वा तज्जनकः अग्निः तत्र भवेदित्येवं रूपेण धूमेन वह्नेः अनुमानं करोति, तदानीं धूमः अनुमापको भवति। एवं तु अत्र शब्दः अर्थः इत्यनयोः कश्चन पृथक् सम्बन्धः एव नास्ति, विद्यमानः सम्बन्धः एक एव। कः? बोध्यबोधकभावः एव। कश्चन भिन्नः सम्बन्धः वर्तते, तेन सम्बन्धेन ज्ञातस्य अर्थस्य अत्र अनुमानमिति चेत् सम्बन्धान्तरस्य आधारेण तत् अनुमापकं भवति इति वक्तुं शक्यते। परन्तु अत्र कश्चन सम्बन्धान्तरविशेषः सम्बन्धान् अत्र अन्यः कश्चन सम्बन्धः नास्त्येव। विद्यमानः शब्दार्थयोः सम्बन्धः एक एव, बोध्यबोधकभावरूपः एव, सः स्वाभाविकः एव, औत्पत्तिकः एव, स्वभावसहजः एव। अन्यान्यसन्दर्भे अन्यान्यसम्बन्धस्य आधारेण तत् अन्यान्यम् अर्थं प्राप्नोति इति वक्तुं न शक्यते एव। केचन शब्दाः वर्तन्ते नानार्थकाः, तेपि नानार्थकाः, एते एव अर्थाः इत्येवं रूपेण निश्चिताः, ते एव अर्थाः तत्कृते स्वाभाविकरूपेण विद्यमानाः अर्थाः बोधकभावरूपेण वर्तते। यथा हरिशब्दः नानार्थकः, सोऽपि नियमितः एव तत्कृते अर्थः। धूमादीनां तु सम्बन्धान्तरमिति तस्य सम्बन्धस्य ज्ञानद्वारेण, नाम जन्यजनकभावरूप कश्चन अन्यः सम्बन्धोऽस्ति खलु, तज्ज्ञानस्य आधारेण, ज्ञान आधारेण बुद्धिजनकत्वम् इति इति विशेषः। तत्र जन्यजनकभावरूपसम्बन्धान्तरेण तत्र धूमस्य अनुमापकत्वं, धूमः वह्नेः अनुमानं करोति इत्येवं रूपेण तत्र विशेषरूपेण उपपाद्यते। अत्र विशेषसम्बन्धः कोऽपि नास्ति, विद्यमानः एक एव सम्बन्धः, सः बोध्यबोधकभावरूपः सम्बन्धः एव। एवं गृहीतसम्बन्धस्य बोधकत्वदर्शनात्, सम्बन्धः कः? बोध्यबोधकभावरूपसम्बन्धः गृहीतः। तादृशगृहीतसम्बन्धस्य बोधकत्वदर्शनात् अनाद्यनुसन्धान अविच्छेदेपि संकेत अज्ञानात् बोधकत्वशक्तिरेव इति निश्चीयते। यत् अनाद्यनुसन्धान अविच्छेदेपि, अत्र बोध्यबोधकभावसम्बन्धः अस्ति, सः सम्बन्धः एक एव वर्तते, सः अनाद्यनुसन्धान अविच्छेदेन वर्तते। पूर्णरूपेण आरम्भाद् एष एव बोध्यबोधकभावसम्बन्धः, शब्दः अर्थं बोधयति, एषः अर्थः इति अर्थबोधकशब्दयोः विद्यमानः अर्थः एवञ्च बोधकः योऽयं शब्दो वर्तते, तयोर्मध्ये विद्यमानः सम्बन्धः अपि अनाद्यनुसन्धान अविच्छेदेनैव वर्तते। नाम तदानीमपि गौः इत्येव, इदानीमपि गौः इत्येव, अग्रेपि सहस्रवर्षानन्तरमपि गौः इत्येव इत्यर्थः इति। एवं यत् अविच्छेदेपि संकेत अज्ञानात् बोधकत्वशक्तिरेव इति निश्चीयते। अतः कश्चित् एतस्य सङ्केतमकरोत् इति सङ्केतज्ञानं नास्ति इति कृत्वा अत्र सः अर्थः बोधकत्वशक्तिः तस्मिन् शब्दे वर्तते। अतः बोध्यबोधकभावसम्बन्ध आधारेण स्वाभाविकः एव अर्थस्य बोधकत्वशक्तिः तस्य शब्दस्य
इति निश्चीयते। एवञ्च वेदः नाम विधिमन्त्रनामरूपादिरूपेण नामधेयादिरूपेण विद्यमानः वेदः यो वर्तते सः स्वाभाविकरूपेणैव अर्थं बोधम् अर्थेन सह सम्बन्धं स्थापयति। अतः अर्थेन सह सम्बन्धः सः सङ्केतितः नास्ति। अतः सः शब्दः नित्यरूपेणैव तमर्थम् उपपादयति। तदभिप्रायेणैव तत्र वेदाः प्रमाणम् इत्येवं रूपेणापि उपपादितम्। एवं रूपेणैव वेदस्य प्रामाण्यं। केनापि सः शब्दसरणिविशेषः उत्पादितः तस्मात् आगतः एषः बोधः इत्येवं रूपेण वक्तुं न शक्यते। यथा काव्यपाठादिकं भवति, पङ्क्त्यादिकम् अन्यत् किमपि भवति, उपदेशादिकं प्रवचनादिकं भवति, तत्तादृशरूपेण सः नास्ति इत्यर्थः। अतः सः वेदः इत्याकारकः पृथक् सर्वप्रथमप्रमाणरूपेणापि अवधारितो भवति। अतः वेदः अपि नूतनरूपेणैव अर्थं बोधयति, प्रत्यक्षादिभिः अवगतमेव अर्थं बोधयति इत्यपि वक्तुं न शक्यते इति। तस्य बोधकत्वशक्तिः वेदस्य स्वाभाविकमेव इति संसाध्य तदग्रे वेदस्य अपौरुषेयत्वं कीदृशम् अस्तु। शब्दः तु आगच्छति, शब्दोऽपि वेदरूपः, वेदोऽपि शब्दरूपः एव, विधिरूपेण मन्त्ररूपेण ब्राह्मणरूपेण भिन्नभिन्नरूपेण वर्तते। तद्वाक्यमपि कस्माच्चित् तत् आरचितमेव स्यात्। अतः सः तत्र कुत्रचित्तु बहुत्र तु ऋषिः देवता इत्यादिकमपि निर्दिष्टं भवति। अतः तैः ऋषिभिः तत् आरचितमेव वाक्यं स्यात् खलु। अतः वेदः अपि पौरुषेयः इत्येव खलु स्यात्। अथवा महापुरुषवचनमिति चेत् ईश्वरोक्तत्वेन रूपेण प्रामाण्यमिति चेत् ईश्वरः महापुरुषः तस्मात् समुत्पन्नः इत्यपि स्यात्। अतः तदानीमपि तस्य पौरुषेयत्वमेव खलु भवति, अपौरुषेयं कथं स्यात् इत्येवं रूपेण पुनः अपि जिज्ञासायां सत्यां भक्ति वेदः अपौरुषेयः इति। वेदानाम् अपौरुषेयत्वं यद्वर्तते तदपि नित्यरूपेणैव तस्य वेदस्य प्रामाण्यं तदपि कथम् इति च अग्रिमग्रन्थभागे साधयति। तत्कथमिति अग्रिमे वर्गे आलोकयामः। एवं बोधकानां पथसङ्घातानाम् इत्यादिना. ಪಾರಾಯಣ ಮಾಡಿ ನೋಡ್ರಿರಾ.